नमस्ते प्रिय प्रेक्षक अत्र श्रीमद वेदव्यासेन विरचितायाः भगवद्गीतायाः ज्ञानकर्मसन्न्यासयोगमिति चतुर्थ अध्यायात् समुद्धृतः 33 श्लोकः अहमत्र पठामि। श्रेयान् द्रव्यमयाद्यज्ञात् ज्ञानयज्ञपरन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते। अथ श्लोकस्य पदच्छेदः श्रेयान् द्रव्यमयाद् यज्ञाद् ज्ञानयज्ञः परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते। अनन्तरं श्लोकस्य अन्वयः भो परन्तप द्रव्यमयाद् यज्ञाद् श्रेयान् भवति ज्ञानयज्ञः भो पार्थ अखिलं सर्वकर्म ज्ञाने परिसमाप्यते। अन्ते श्लोकस्य सारांशश्च भो धीर अर्जुन द्रव्यमयाद् यज्ञाद् ज्ञानमय यज्ञः श्रेयस्करः भवति सर्वकर्माणि ज्ञाने परिसमाप्तिं प्राप्नुवन्ति इति श्लोकस्य सारांशः। धन्यवादः।